एकबाहवक्षिचरणाः केचिद्दिव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः। कबन्धायुर्धुर्दिव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः। कबन्धाश्छिन्नशिरसः खड्गशत्रिष्टिपाडयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः। पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या साभवत्तत्र यत्राभुत्समहारणः। सोडितौघा महानद्यः सद्यस्तत्र प्रसुस्रुवुः मध्ये चासुरसैन्यस्य वाराणसुरवाजिनां छडेन तन्महासैन्यं मसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्त्रीडारूढमहाचयम्। स च सिंहो महानाद मृत्युजन्धुतकेसरः शरीरेभ्यो मरारीणा मसूनीव विचिन्वते। दिव्यागणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तु सुरदेवाः पुष्पवृष्टिमुचो दिवे। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम 2. अध्यायः।